आतो न इन्द्रक्षुमन्तं चित्रं ग्राभं सङ्ग्रभाया महाहस्ति दक्षिणेन विद्माहि त्वा तु वि कूर्मिन्तु विदेष्णन्तु विमगम् तु विमात्रमवोभिः न भीमन्नगां वारयन्ते एतोऽन्विन्द्रं स्तवामेषा आनं वस्वस्वराजं न राधसामर्दिषन्नः प्रस्तोषदुपगासिशत्रवत्सामगीयमा आनम् अभिराधसा आनो भरदक्षिणेनाभिसव्येन प्रमृषा इन्द्रमानो वसोर्निर्भाक् उपक्रमस्वा भरदृषता दृष्णो जनानाम् अदा वेदाः इन्द्रय उनुते अस्ति वाजो विप्रे सनित्वः अस्माभिः सुतं सनुहि जुवस्ते वाजा अस्मभ्यं विश्वश्चन्द्राः वशैश्च मक्षूजरन्ते गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पता न शृण्वन्नोति विस्सीदसादनम् निषुषीद गणपते गणेशु त्वामाहुर्विप्रथमं कवीनां नृते त्वत्क्रियते किञ्च महामर्कं मघवञ्चित्रमर्च अभिख्यानो ओ सके सखे ए भो दिवसुपते भक्ते चिदा भजारागे अस्मान् ॐ शान्तिश्शान्तिः शान्ति शान्ति